मगाशी आपण म्हणालात की मेकॉलेनी आध्यात्मिक आणि सांस्कृतिक परंपरेपासून आपली नाळ तोडली आहे, आणि मला वाटतं भारतीय ज्ञान परंपरा केंद्र नेमकं ह्याच हेतूने इथे निर्माण झालेलं आहे की ही नाळ पुन्हा कुठेतरी जोडली जावी, आणि ती सुद्धा पुन्हा आयटीचा उपयोग नक्कीच इथे होणार आहे, पण टेलिफोनिक कॉन्फरन्स कॉल्स किंवा असं न होता तो जो स्पर्श आहे तो महिन्यात एकदा या हृदयीचे त्या हृदयी घालण्यासाठी इथे आपण सगळ्यांनी जमलं पाहिजे, आणि मला वाटतं ह्याच हेतूने हे केंद्र चालू झालेलं आहे. संस्कृतमध्ये एक सुंदर सुभाषित आहे, माता पिता गुरुश्चैव त्रया वंद्या नृणाम सदा चत्वारी तस्य वर्धन्ते आयुर्विद्या यशोबलम. When we salute our mother, father and our guru, then four things get increased. They are ayu, that is life, vidya, that is knowledge, yasha, that is fame and bala. And when Chamukrishna Shastri Mahodaya is here, naturally we are eagerly waiting for his blessings. So I request Mahodaya that we are really waiting for your blessings. इंद्र स्नेहलता गौरी महोदयेभ्यः नमः, सभासदेभ्यः नमः. आरम्भे वैदिकप्रार्थना आसीत्, बहु उत्तमं. परम्परा संरक्षणं, भारतीयपरम्परा अध्ययनकेन्द्रस्य आरम्भः वैदिकसभा आरम्भे वैदिकप्रार्थना. अस्माकं परम्परा वैदिकपरम्परा इत्युक्ते परम्पराद्वयमस्ति, पुनः शब्दपरम्परा अर्थपरम्परा इति. इदानीं केवलं वैदिकपरम्परा इत्युक्ते शब्दपरम्परा केवलं संरक्षिता, तदपि आवश्यकम्. अर्थपरम्परा विषये अपि चिन्तनं करणीयं. शब्दपरम्परा अपि सामान्या न. वेदः पौरुषेय अथवा अपौरुषेय इति चर्चा अस्ति, पुरुषनिर्मित अथवा अपुरुषनिर्मित इति चर्चा. पश्चिमदेशीयाः वदन्ति, आधुनिकाः वदन्ति वेदः पुरुषनिर्मितः इति. परन्तु अस्माकं भारतीयानां श्रद्धा पौरुषेय न अपौरुषेय, मानवनिर्मितः न. यदा एकवारं स्वामी चिन्मयानन्दजी गीताव्याख्यानं करोति स्म, गीताज्ञानयज्ञसमये एकः प्रश्नं पृष्टवान्, एतत् अपौरुषेय इति यदा वेदाः अपौरुषेयः इति यदा चिन्मयानन्दः उक्तवान्, सभिकः प्रश्नं पृष्टवान्, कथं तर्हि देवनिर्मितः चेत् मानवः कथं प्राप्नोति इति. तर्हि चिन्मयानन्दजी एकम् उदाहरणम् उक्तवान्. इदानीं कुत्रापि एक आकाशवाणीकेन्द्रे सङ्गीतप्रसारः भवति, भवान् गृहे रेडियो मध्ये शृणोति, तत् मुम्बईकेन्द्रस्य ध्वनिं श्रोतुं शक्नोति, देहलीकेन्द्रस्य श्रोतुं शक्नोति, अथवा बेङ्गळूरुकेन्द्रस्य श्रवणं साध्यं. कथं? यत् ट्यूनिङ्ग् करोति, यत् स्टेशन् ट्यूनिङ्ग् करोति तत् स्टेशन् शृणोति. अत्रापि तथैव, अत्र रेडियो मध्ये ध्वनितरङ्गः अस्ति, तत्र ज्ञानतरङ्गः अस्ति, ट्यूनिङ्ग् करोतु प्राप्नोति इति. भवतु एकं व्याख्यानं. परम्परा संरक्षणार्थम् अत्र या भारतीयज्ञानपरम्परा अध्ययनकेन्द्रस्य आरम्भः अभवत्, प्रथम अक्षरमेव पश्यतु, भारतीय इत्यत्र भा, भा इत्युक्ते प्रकाशः, भा शब्दस्य अर्थः प्रकाशः. प्रकाशः इत्युक्ते ज्ञानं, प्रकाशेन ज्ञानस्य अपरशब्दः प्रकाशः इति, प्रकाशस्य अपरशब्दः ज्ञानं. रथः, भायां रथः भारतः, भायां रथः इत्युक्ते ज्ञाने रथः, रथः इमर्स्ड्, ए पर्सन् और ए कम्युनिटी हु इस् इमर्स्ड् इन् नालेज् इस् भारत. भारतशब्दस्य एषः अर्थः अस्ति. इण्डिया शब्दस्य अर्थं वदतु, इण्डिया शब्दस्य अर्थं वदतु, इण्डिया शब्दस्य अर्थः नास्ति. भारतशब्दस्य एतादृश यः या भारतीयज्ञानमध्ये तल्लीनः रथः भारतः. तर्हि भारतस्य परम्परा का? ज्ञानपरम्परा एव. तस्य भारतीयज्ञानपरम्परायाः उद्घाटनम् अभवत्. इदानीम् अत्र चिन्तयतु, दीपः नास्ति, प्रकाशः एव नास्ति, सर्वत्र
दीपः नास्ति इत्युक्ते अंधकारः अंधकारः इति किमपि नूतनं नास्ति प्रकाशस्य अभावः अंधकारः तावदेव अंधकार इति लाइट इति अस्ति प्रकाश इति एकम अस्ति परन्तु अंधकार इति एकम वस्तु नास्ति प्रकाशस्य अभावः इदानीं अत्र प्रकाशः आवश्यकः किं करोति एकं स्विच नोदनं करोति दीपः न ज्वलति अत्र एक स्विच नोदनं करोति दीपः न ज्वलति तत् स्विच नोदयति दीपः न ज्वलति यत्किमपि स्विच नोदनं करोतु दीपः न ज्वलति किमर्थं तत्र मेन स्विच ऑफ अस्ति मेन स्विच ऑन करोतु सर्वदीपः ज्वलति भारतस्य वर्तमान अंधकारे दीपज्वालनाय बहुविध प्रयत्नः भवति परन्तु दीपः न ज्वलति किमर्थं संस्कृतम् इति एक मेन स्विच ऑफ अस्ति तत् ऑन करोतु समग्र भारतदेशे प्रकाशः भवति अंधकार निवारणं भवति तदस्माभिः तदर्थं भारतीय ज्ञानपरंपरा अध्ययनकेन्द्रं मेन स्विच ऑन करणार्थम् एतदस्ति भारतीय ज्ञानपरंपरा अध्ययनकेन्द्रं महत्कार्यमिदं सामान्यं न एतत् भारतीय ज्ञानपरंपरा अध्ययनकेन्द्रद्वारा भारते सर्वत्र प्रकाश ज्ञानप्रकाशः भविष्यति इति मम विश्वासः अस्ति परंपरापि ज्ञानपरंपरा त्यागपरंपरा इति परंपराद्वयं भारतस्य भारतस्य वैशिष्ट्यं किम् एकं ज्ञानपरंपरा द्वितीयं त्यागपरंपरा वाक्यद्वयं सा विद्या या विमुक्तये त्यागेनैकेन अमृतत्वमानुषुः मुक्त्यर्थमपि ज्ञानं अमृतत्वार्थं त्यागः सा विद्या या विमुक्तये इति प्राचीनवाक्यम् आधुनिकं या विद्या सा नियुक्तये नियुक्ति नाम